अस्तु। यस्य ज्ञानदया सिन्धोरगाधस्यानघागुणाः सेव्यतामक्षयो धीराः स श्रिये चामृताय च। नमः परमात्मने नमः पाणिनिकात्याय न पतञ्जलिभ्यः। मान्यः वयम् अमरकोशः इत्याख्यस्य ग्रन्थस्य स्वर्गवर्गस्य प्रथमकाण्डस्य स्वर्गवर्गं पठन्तः स्मः। गते पाठे अस्माभिः किं किं पठितम् इति एकवारं स्मरामः। अस्माकं चतुश्चत्वारिंशः पाठः गतपाठः प्रवृत्तः। तत्र पञ्चचत्वारिंशं पद्यं वयं पठितवन्तः। पुलोमजाशचीन्द्राणि नगरी त्वमरावती हय उच्चैश्रवाः सूतो मातलिः नन्दनं वनम्। पद्येऽस्मिन् त्रीणि इन्द्रपत्न्याः, इन्द्रपुरस्य एकम्, इन्द्रस्य अश्वस्य एकम्, इन्द्रसारथेः एकम्, इन्द्रवनस्य च एकं नाम अस्माभिः पठितम्। अधुना तावत् अस्माकं क्रमे पञ्चचत्वारिंशस्य पाठस्य आरम्भः भवति। किञ्च स्वर्गवर्गस्य षट्चत्वारिंशं पद्यम् अधुना वयं पठामः। स्यात् प्रासादो वैजयन्तः जयन्तः पाकशासनिः ऐरावतो भ्रमातङ्गैरावणाभ्रमुवल्लभाः। अत्र इन्द्रस्य इन्द्रगृहस्य एकं नाम, तस्य पुत्रस्य नामद्वयं, तस्य गजस्य च चत्वारि नामानि अद्य अस्माभिः पठनीयानि सन्ति। आदौ तस्य गृहस्य यत् नाम वर्तते वैजयन्तः, तद्विषये वयं विचारयामः। स्यात् प्रासादो वैजयन्तः इति। तत्र व्याख्याता कथयति, वैजयन्त्यः पताकाः सन्ति यस्य। वैजयन्त्यः अर्थात् पताकाः। वैजयन्ती इति पताका शब्दस्य पर्यायवाचक शब्दः भवति, वैजयन्ती इति। ततः तत्र अर्ष आदिभ्योच् इति कथयति। तदस्यास्त्यस्मिन्निति मतुप इति मतुपः यः अर्थः वर्तते, तस्मिन्नेव अर्थे तद्धितेषु अच् प्रत्ययः अपि श्रूयते, परन्तु अर्ष आदिगणे ये शब्दाः पठिताः सन्ति तेभ्यः एव एषः अच् प्रत्ययः भवति, सः च आकृतिगणः भवति। अतः वैजयन्ती इति एतस्मात् अच् प्रत्ययः भवति। यस्येति चैत्यनेन वैजयन्ती इत्यत्र ईकारोत्तर तकारोत्तरवर्तिनः ईकारस्य लोपः भवति। वैजयन्त वैजयन्ता पुनः विभक्तिकार्ये कृते वैजयन्तः इति शब्दः सिद्धः भवति। महोदय, क्षम्यतां, आ, तत्र पताकाः इत्युक्ते गृहम् इति नास्ति ध्वजः किल? ध्वजः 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 किल, परन्तु गृहं नास्ति, गृहम् इति अर्थे लिखितं तत्र। न न, गृहं तु वैजयन्तः इति। ओ, वैजयन्तौ वैजयन्ताः एवं रामशब्दवत् रूपाणि अस्य भविष्यन्ति। अस्तु। सः शब्दः कथं सिद्धः, तस्य मूले किम् अस्ति तद् व्याख्यात्र उच्यते।
नाम अस्तु अस्तु महोदय। वैजयन्त्यः याः पताकाः ताः यस्मिन् गृहे सन्ति अथवा यस्मिन् प्रासादे सन्ति तादृशः एषः प्रासादः वैजयन्तः प्रासादः अस्ति एवम् अस्तु अस्तु। इति अत्र मत्तुपर्थे अच् प्रत्ययः वैजयन्ती इति ईकारान्तस्त्रीलिङ्गशब्दात् यदा विधीयते तदा वैजयन्त इति शब्दः सिद्धः भवति। सम्यक् अस्तु अस्तु महोदय, धन्यवादः। एवम्। महोदय अत्र अत्र एका पंक्ति लिखिता महोदय वैजयन्ती पताकायां जयन्ती पादपे स्त्रियः महोदय अस्य को अर्थः कस्य कस्य अर्थः? हा हा, अधः महोदय अत्र अस्तु। वैजयन्तो महेन्द्रस्य ध्वजप्रासादयोः पुमान् नाम वैजयन्तशब्दः यः अस्ति सः महेन्द्रस्य नाम इन्द्रस्य ध्वजार्थे प्रासादार्थे च प्रयुज्यते अपि च पुल्लिङ्गे प्रयुज्यते इति भावः। यः च अधुनैव शब्दः अस्माभिः पठितः। अग्रे कथयति वैजयन्ती पताकायां नाम वैजयन्ती इति शब्दस्तु पताकार्थे प्रयुज्यते किञ्च जयन्ती पादपे एकः वृक्षः अथ पादपः पादपः नाम लघुवृक्षः पौधा हिन्द्यां वदन्ति जयन्त्याख्ये पादपे अपि एषः शब्दः प्रयुज्यते वैजयन्ती इति। परन्तु पताकार्थे जयन्ती पादपार्थे च स्त्रीलिङ्गे एषः शब्दः प्रयुज्यते इति लिङ्गभेदः उच्यमानः अस्ति मन्यः। अस्तु महोदय आम् अत्र तिङन्त् अस्ति किमिति? किमर्थं महोदय पादपूर्णार्थं स्यात् प्रसादो भजयन्ति हा प्रथमं पुनः वदतु तिङन्तम् भवतः ध्वनिविच्छेदः जातः पुनः वदतु। अस्तु इदानीं श्रूयते महोदय आम् श्रूयते। महोदय मम प्रश्नः अस्ति अत्र प्रथमं शब्दमस्ति स्यात् तिङन्तं हा प्रथमः शब्दः स्यात् तिङन्त। स्यात् अस्य प्रयोग किमर्थं महोदय पादपूर्णार्थे अस्य पुनः किम्? अस्य अस्य प्रयोगः किमर्थम् हा नाम वैजयन्तः प्रासादः स्यात् नाम तत्र भवेत् लिङ्लकारः अस्ति विधिलिङ्लकारः अस्ति विधिलिङ्लकारश्च बहुषु अर्थेषु प्रयुज्यते खलु विधि निमन्त्रण आमन्त्रण सम्प्रश्न प्रार्थना सम्प्रश्न प्रार्थनेषु लिङ् अधीष्टते महोदय जी अधीष्ट अधीष्टम् अधीष्टमपि अस्ति तर्हि अत्र नाम एवं तस्य नाम्नः विधानं कृतम् अस्ति अतः प्रयुक्तं स्यात् इति नाम इन्द्रस्य प्रासादस्य विधानम् एवम् अस्ति विधिः एवम् अस्ति सः वैजयन्तः अस्ति वस्तुतः भवति इति अर्थः अस्ति अत्र नाम इन्द्रः प्रासादः प्रासादः वैजयन्तः स्यात् इति भवति इत्यर्थः अस्ति। वर्तमानार्थे लिङ्लकारः भवति वा इति द्रष्टव्यम्। इदानीं यथा कौमुद्यां तु सर्वत्र काशिकाकारः सूत्रार्थं तथा न लिखति नाम एकक्षणम् जी महोदय कक्षायाम् अस्मि समाप्य करोमि 8 वादने अस्तु अस्तु आम् तर्हि कौमुद्याम् अपि सूत्रार्थः लिख्यते खलु किम् इकस्थाने यण् स्यात् अचि काशिकाकारः तु तथा न काशिकाकारः तु भवति इति भूधातोः प्रयोगं करोति इकस्थाने यण् भवति पश्यन्तु दर्शयामि काशिकाकारः कुत्रापि लिङ्गः प्रयोगं न करोति एतत् किमर्थं वदामि अत्र काचित् दृष्टिः लप्स्यते वदामि
सिद्धान्तकौमुद्यमेव स्यात् इति प्रयोगं कुर्वन्ति आमाम्। किल? आम्, तत्तु दृष्टमेव। अत्र पश्यन्तु, काशिका भवति इति कथयति, पश्यन्तु। अचि परतः कमपि सूत्रार्थं पश्यन्तु काशिकायां, यथा एतदस्ति भवति, कुत्रापि गत्वा पश्यन्तु, नमाङ्योगे काशिका भवति सर्वत्र। परन्तु कौमुदीकारः तु क्वचित् वर्तमानकालमपि प्रयुङ्क्ते, तथा नास्ति। अडाटौ न स्तः, स्तः नाम वर्तमानकालः, अस्ति स्तः सन्ति। अन्यत् स्वीकुर्वन्तु, यथा इको एणजि इत्येव अधुनैव स्वीकुरुतं खलु। तर्हि किमर्थम् एषा एकरूपता नास्ति? अत्र पश्यन्तु, स्यात् इकः एणसि, स्यात् नाम विधिलिङ्ग् अस्ति, नाम विधिः अस्ति एषः शास्त्र। ऐसा होता है। न तत् सत्यम्, ऐसा होता है इति तु सत्यम्। वो तो एक, चलो ठीक है, हम अनुवाद का सहारा ले रहे हैं, परंतु तत्र लाजिक् शास्त्रीयमपि किमपि अस्ति वा इति इति चेत् ऐसा होता है तदेव, नाम तत्रापि सः शास्त्रीयः अर्थः तत्रापि आगच्छत्येव। विधानार्थे लिङ् भवति खलु, अतः नाम एतानि सूत्राणि सर्वाणि अपि विधानविशेषं कुर्वन्ति। विधिः अस्ति एषः, शास्त्रविधिः अस्ति एषः, अतः एतं विधिं वक्तुं विधिलिङ्लकारः प्रयुज्यते दीक्षितवर्येण तत्र तत्र। परन्तु सर्वात्मना एवं विधिम् अप्रयुज्य लट्लकारेण अर्थः न सम्भवति तथा नास्ति। लट्लकारेणापि अर्थः सम्भवति एव। अतः एव अधुनैव एकत्र स्तः इति, अडाटौ न स्तः इति उक्तं खलु, अतः तेनापि बोधः भवति। अतः अत्र तु नाम यथा एतदस्ति खलु, यत्र अधुना भवतां प्रश्नः प्रवृत्तः, दर्शयामि। हा, अत्र तु बहूनि प्रयोजनानि भवन्ति। एकं तु छन्दसः मर्यादायां स्थित्वा विषयः उक्तः भवेत्, स्यात् इति योजनेन अनुष्टुपः अष्टमाक्षरम् अथवा प्रथमम् अक्षरं पूर्तिं गच्छति। स्या, प्रा, सा, दः, वै, जयन्त्यः, वैजन्तः इति अष्टौ अक्षराणि अनुष्टुप् छन्दसि भवन्ति। अतः यदा पद्यमाध्यमेन कश्चन विषयः कथ्यते केनचन, तदा तस्य सविधे, नाम विषयकथयितुः सविधे बहु बिग् चैलेंजेस् भवन्ति। तेन छन्दसः मर्यादायां भाव्यं, विषयस्य अन्तर्भावः करणीयः, विषयात् बहिरपि न गन्तव्यं, श्लोकः अपि न नष्टः भवेत्। तद् अतीव विलक्षणकार्यं भवति। आम्, यथा अन्यासु भाषासु मुक्तकपरम्परा अस्ति कवित्वे, नाम कवि काव्यं लिखामः, परन्तु तत्र निर्बन्धः न भवति, भावाः भवन्ति तावदेव। प्रासः अस्ति वा न वा, अलङ्कारः अस्ति वा न वा इति न, भावाः भवन्ति तत्र। संस्कृतेन अपि तथा भवति। मुक्तकम् अत्रापि अस्ति, तत्र इदानीम् अग्रे दीर्घः अपेक्षितः, ह्रस्वः अपेक्षितः इति नास्ति, मुक्तकरूपेण अत्रापि चलति। आधुनिकानि गीतानि, काव्यरूपाणि यानि गीतानि सन्ति, तानि मुक्तकरूपाणि एव भवन्ति। परन्तु पद्येषु यदा निबन्धनं करणीयं कस्यचन विषयस्य, तर्हि तत्र तु अत्यन्तं क्लिष्टैः नियमैः तत्र स्थातव्यं भवति। विषयः अपि कथनीयः, ततः बहिरपि न गन्तव्यं। तर्हि पश्यन्तु, एवं रीत्या व्यासादयः अथवा ऋषयः महर्षयः सर्वं पुराणम् अथवा विषयं समग्रं पद्येषु, पद्यस्य एकमपि अक्षरम् इतस्ततः न भवति। यत्र दीर्घः अपेक्षितः तत्र दीर्घः एव, यत्र ह्रस्वः अपेक्षितः तत्र ह्रस्वः एव, यत्र पादे अष्टौ अक्षराणि अपेक्षितानि तत्र अष्टौ एव, यत्र 12 मात्रात्मकः छन्दः अस्ति, मात्रात्मकं छन्दः वर्तते, तत्र 12 मात्राः एव भवन्ति। अतः एतदपि विधानमेव अस्ति। नाम अमरकोशकारः अपि
वाङ्मयात् शब्दान् स्वीकृत्य विधानं नाम तेषाम् अत्र कथनपरतया विधानं कुर्वन् अस्ति, अतः विधिलिङ्गलकारः अत्र प्रयुक्तः। लोके लटः अर्थे अपि विधिलिङ् भवति इत्येतदर्थं तु लकारार्थप्रकरणम् एकवारं पश्यन्तु। सद्यः मया न स्मर्यते लटः अर्थे विधिलिङ् स्यात् इति, स्यादपि, परन्तु सर्वम् एकवारं दृष्ट्वा वक्तुं न शक्ष्यामि। तथा यदि अस्ति तर्हि तु समस्या एव नास्ति, तर्हि वैजयन्तः प्रासादः अस्ति इति अर्थः लप्स्यते यदि अस्ति तथा। यदि नास्ति तर्हि विद्यादिषु तत्र यङ्कमपि एकम् अर्थं युक्तियुक्तं प्रकृते संस्थाप्य अर्थसङ्गतिं कर्तुं शक्नुमः इति अस्ति विषयः। स्पष्टं वा अथवा भ्रमाय जातं वा? न न न, अस्तु महोदय, हा, धन्यवादः। अस्तु। महोदय, अन्ततो गत्वा व्यज्यन्त इति अर्थद्वयं भवति महोदय, ध्वज अपि च प्रासाद। प्रथमं किम् उक्तवान् भवान्? ध्वजम्। न, ध्वजार्थे तु वैजयन्ती स्त्रीलिङ्गे एव। न न न न। किन्तु हाँ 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 हाँ, पुल्लिङ्गे अत्र महोदय। अस्ति वैजयन्त महेन्द्रस्य ध्वजप्रासादः। हाँ, केवलम् इन्द्रस्य ध्वजः चेत् पुल्लिङ्गता इति एतत् श्लोकानुसारेण ज्ञायते। यतः किमुक्तं महेन्द्रस्य ध्वजप्रासादयोः, सम्यक्। अपि च इन्द्रस्य एव ध्वजः तदा पुल्लिङ्गे, इन्द्रस्य प्रासादः तदा एव पुल्लिङ्गे। मम किन्तु भवतः च कोऽपि ध्वजः पताका अस्ति चेत् स्त्रीलिङ्गे, वयं पुल्लिङ्गे प्रयोक्तुं न शक्नुमः। प्रयुञ्ज्महे चेत् तर्हि वयमपि इन्द्राः भवेम। इत्युक्ते महोदय, यत् किमपि अन्- अन्यत् ध्वजमस्ति तत्र वैजयन्ती इति स्त्रीलिङ्गम्। प्रयोगसाधु स्त्रीलिङ्गम्। अस्तु। पुनः वैजयन्ती शब्दः अपि साध्यते तत्र वि उपसर्गपूर्वकात् जी जये इति धातोः। अग्रे अस्माभिः पठिष्यते, अत्र पश्यन्तु त्रिभुवः इत्यादि उणादिसूत्रद्वारा झच् प्रत्ययः क्रियते। अत्र पश्यतु झच्, तर्हि वि जि झच्, झचः झोन्तः इत्यनेन अन्तादेशः भवति। धातोः गुणः अयादेशः जय अन्त जयन्त, वि उपसर्गः जयन्त, विजयन्तः, विजयन्तः एव विजयन्तः, हाँ, विजयन्तः एव वैजयन्तः। प्रज्ञादिभ्यश्च इत्यनेन स्वार्थे अण् भवति। विजयन्तः एव वैजयन्तः। ततः स्त्रीत्वविवक्षायां टिड्ढाणयद्वय सच, यतः प्रज्ञादिभ्यो ण इत्यनेन अण् क्रियते खलु, टिड्ढाणयद्वय सच इत्यादिना ङीप् भवति, वैजयन्ती इति रूपं सिद्धं भवति। नाम व्याख्याता उपरि वैजयन्त एतस्य किञ्चित् मूलं गतवान्, वैजयन्ती इति एतस्मात् अच् प्रत्ययं कृतवान्। अहं भवतः वैजयन्ती एतस्य शब्दस्य अपि मूलं नीतवान्, वि जि झच् पुनः स्वार्थे अण् प्रज्ञादिभ्यश्च स्वार्थ अण्णन्तत्वात् ङीपि वैजयन्ती इति शब्दः सिद्धः भवति। अग्रे कदाचित् पताकापर्यायेषु एतन्नाम पठिष्यते, तदा एषा चर्चा करिष्यते। तत्समः नाम तत्तुल्यः एव शब्दः किञ्चित् व्युत्पत्तिदृष्ट्या अग्रिमः अत्र आगच्छति। हा, जयन्तः पाकशासनिः, एतत् नामद्वयमस्ति तस्य पुत्रस्य जयन्तः। अत्र मया उक्तमेव अधुना जयति। त्रिभुवः एकवारं पश्यामः, उणादि समग्रं सूत्रं न स्मरामि। त्रिभु कथं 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 न आयाति। त्रिभुवः, त्रिभुवः उणादि 3 128 क्या प्रत्यय है? झच। चलो झच से ट्रेस कर लेते हैं फिर। झच, हाँ अच्छा, दीर्घ दीर्घ तृकार तर्हि अत्र लेखने दोषः अस्ति। अत्र अत्र
टीकायां दीर्घः तृप्लवनसन्तरणे त्रिभुवहि वसि भासि साधि गडि मण्डि जि अत्र पश्यन्तु जि धातुः अस्ति नन्दिभ्यश्च एतेभ्यः झच् प्रत्ययः भवति जि पश्यन्तु अत्र जयन्तः शक्रपुत्रः अतः एतेन झच् झचः झ अवशिष्यते चित् प्रत्ययः अन्तादेशः भवति धातोः गुणः सार्वधातुकारधातुकयोः अयादेशः जयन्त इति रूपं सिद्धं भवति सम्यक् पाकशासनः इति नाम इन्द्रनामसु पूर्वं पठितं खलु तस्य व्युत्पत्तिः पूर्वं विचारिता ततः अत्र अधिकं किमपि नास्ति पाकशासनस्य अपत्यम् इति अर्थे अत इञ यथा दशरथस्य अपत्यं दाशरथिः तद्वत् पाकशासनस्य अपत्यं पाकशासनिः इत्यपि इन्द्रपुत्रस्य नामान्तरं भवति तावदेव पाकशासनम् इत्युक्ते किम् अस्ति महोदय? तत्पूर्वं पठितमस्ति महोदय एकवारं तत्र एवं वा? पश्यति वा यत् अहमपि न स्मरामि तत् न महोदय, तत्र पाक् इति कश्चन दैत्यविशेषः, हा पाक् शासनं करोति तस्य शासनं करोति हा आम् सत्यं सत्यं वदतु धन्यवादः महोदय। इति पठितमासीत् सत्यम् तत्र शक्रपुत्रः इति उक्तं शक्रपुत्र शक्रः नाम इन्द्रः शक्रस्य पुत्रः तत् नाम पठितं वा? आगतं स्यात् कदाचित् आगतं वा न पठितम् इति भासते न न पठितं चेत् तर्हि भवितुमर्हति अन्यत्रापि नामानि भवितुमर्हन्ति अस्तु अस्तु यथा एकक्षणं तत्र नैव आगमिष्यति शक्र पठितः खलु वृद्धर्षभासुना असीरः पुरुहूतः पुरन्दरः सत्यं सत्यं जिष्णुर्लेखर्षभः शक्रः शतमन्युर्दिवस्पतिः सम्यक् सत्यं धन्यवादः। हम्म। महोदय, अत्र जीवन्त्यां सिंह पुच्छायां च इन्द्रपुत्रं च अस्य जी पङ्क्तिको अत्र महोदय हाँ पङ्क्तिद्वयम् अस्ति महोदय, अस्मिन् तत्र पुटे एव व्याख्याने। प्रथमपुटे जयन्तौ ऐन्द्रिगिरीशौ जयन्त्युपमा पताकयोः जीवन्त्यां सिंहपुच्छ्यां च इन्द्रपुत्र्यां च जयन्तौ जयन्ता वैन्द्रिगिरीशौ ऐन्द्रीकः अस्ति ऐन्द्री इन्द्रस्य अपत्यम् ऐन्द्रिः अत इय इति नाम जयन्तशब्दः इन्द्रपुत्रार्थे अस्ति किञ्च गिरिशार्थे अपि अस्ति गिरौ शेतेति गिरिशः गिरिशः तर्हि कस्मिन् शिवस्य अर्थे अपि प्रयुज्यते प्रायः अथवा विशेषेण कस्य अर्थे प्रयुज्यते कोशान्तराणि अपि द्रष्टव्यानि तत्र गिरिशः प्रसिद्धार्थः कः शिवः शिवार्थे अपि प्रयुज्यते तर्हि शिवार्थे अपि जयन्तशब्दः प्रयुज्यते इति एषः कथयति जयन्ती उपमा पताकयोः जयन्ती शब्दः जयन्त्युपमा उपमार्थे अपि अस्ति पताकार्थे अपि अस्ति जीवन्त्यां सिंहपुच्छ्यां च नाम जीवदवस्थायां वर्तते या सिंहपुच्छी तस्य अर्थे अपि अस्ति इन्द्रपुत्र्यां च इन्द्रस्य पुत्री अपि उच्यते जयन्ती इति तर्हि सिंहपुच्छी किम् अस्ति एतत् द्रष्टव्यम् अमरकोशे तत्र औषधनामसु आगमिष्यति किमपि औषधम् अस्ति कोई ऐसी औषधि है जिसे सिंहपुच्छी कहते हैं चित्रपर्णिका कृष्णिपर्णी इत्यादीनि तस्य अन्यानि नामानि अपि सन्ति तर्हि सा यदा सिंहपुच्छाम् एतत् पृथक् पृथक् न चकारग्रहणेन पृथक् पृथक् अपि स्वीक्रियते सिंहपुच्छी इति अर्थे अपि जयन्ती शब्दः प्रयुज्यते जीवन्त्यां या जीवदवस्थायाम् अस्ति या कापि तस्याः अर्थे अपि एतदुच्यते इन्द्रपुत्र्याः अपि अर्थे स्पष्टम्
स्पष्टं महोदय, धन्यवादः। इदानीम् इन्द्रस्य गजस्य तत्र चत्वारि नामानि वर्तन्ते। ऐरावतो भ्रमातङ्गैरावणाभ्रमुवल्लभाः इति। तत्र प्रथमं नाम अस्ति ऐरावतः, द्वितीयम् अस्ति अभ्रमातङ्गः, तृतीयमस्ति ऐरावणः, ऐरावणः, चतुर्थम् अस्ति अभ्रमुवल्लभः, ऐरावण प्लस् अभ्रमुवल्लभः इति चत्वारि नामानि सन्ति। कथं कथं व्युत्पत्ति पश्यामः। ऐरावतः इत्यस्य पश्यामः आदौ। इरा, इराः अर्थात् उदकानि, जलं, जलं, जलानि सन्ति अस्मिन् इत्यर्थे इरा शब्दात् मतु प्रत्ययः भवति। तर्हि इरा, उदकानि सन्ति, इरौ, इरावत्यब्धौ, इरावती शब्दः अब्धार्थे, अभ्यर्थे नाम समुद्रार्थे प्रयुज्यते। तर्हि इरा शब्दात् मतुः भवति, मतुपः मत अवशिष्यते, मकारस्य वकारः भवति, माधुपदायाश्च मतोर्वयवादिभ्यः इत्यादीनि सूत्राणि सन्ति। तेनैव अत्र मकारस्य वकारः भवति, नाम तत्र अन्यानि अपि सूत्राणि सन्ति मकारस्य वकारं कर्तुं भिन्नभिन्ननिमित्तेषु। तर्हि इरा वत्, सम्यक्। तत्र भवः नाम इरावती यः भवति सः ऐरावतः। तत्र भवः इत्यर्थे इरावत शब्दात् अण्, अणः अवशिष्यते, आदिवृद्धिः ऐरावत्, ऐरावत विभक्तिकार्यकृत ऐरावतः। समुद्रे प्रायः मन्थनात् एषः निर्गतः स्यात् वा इति अतः उक्तम्। पौराणिक आम् आम् महोदय, तस्मात् एवम्। द्वितीयं नाम भवति अभ्र, अभ्रमातङ्गः, तद्विषये कथ्यते। अभ्रं मेघः, अभ्रं नाम मेघः, तदात्मकः मातङ्गः। हम्म, अभिप्रायः भवति यत् अभ्रस्य नाम मेघस्य अधिष्ठाता एषः मातङ्गः भवति। मातङ्गः अपि गजनामसु भवति। मातङ्गः एतस्य अर्थः गजः इति भवति, परन्तु एषः सामान्यः गजः नास्ति। अभ्राणां मेघानाम् अधिष्ठाता एषः वर्तते। तदात्मकः, तदात्मकः नाम मेघात्मकः मातङ्गः एषः वर्तते। तत् आत्मा यस्य, तर्हि तच्छब्देन कः ग्राह्यः? अभ्रङ्ग्राह्यं, मेघः ग्राह्यः। तर्हि एवमपि अर्थः निर्गच्छति यत् मेघः तस्य गजः अस्ति, मेघः तस्य गजः अस्ति इति। अथवा कल्पद्रुमं पश्यामश्चेत् तत्र अस्ति मेघानाम् अथवा अभ्रस्य अधिष्ठाता स्वामी सः अस्ति, अतः अभ्रमातङ्गः इति अस्ति। तर्हि अभ्रात्मकः मातङ्गः, अभ्रमातङ्गः इति उत्तरपदलोपि समासः अत्र उच्यमानः अस्ति ग्रन्थकारेण। शाकपार्थिवादीनां सिद्धये उत्तरपदलोपस्योपसङ्ख्यानम् इति वार्तिकम् अस्ति। तर्हि आत्मक इति यद् उत्तरपदमस्ति तस्य लोपः भवति। अभ्रात्मकः मातङ्गः इति स्थिते आत्मक एतस्य लोपः भवति, अभ्रमातङ्गः इति जायते। प्रकारान्तरेण अपि विग्रहः उच्यते। अभ्रम्, अभ्रे शाकल्यलोपः अस्ति अत्र। अभ्रे अर्थात् आकाशे, मेघे वा विद्यमानः मातङ्गः इति। सः आकाशे एव डयनं करोति, अथ तत्र विद्यमानः मातङ्गः अभ्रमातङ्गः इति केवलसमासः आश्रयणीयः। आकाशे मातङ्गः, आकाशमातङ्गः एवमपि वक्तुं शक्यते। अथवा आकाशविद्यमानः मातङ्गः, आकाशमातङ्गः, उत्तरपदलोपः अत्रापि विद्यमानशब्दस्य उत्तरपदलोपार्थम् अत्रापि तत्पुरुषः आश्रयितुं शक्यते। बहुविधरीत्या व्युत्पत्तिः वक्तुं शक्यते। सम्यक्। महोदय, तद् आत्मक इति
पुनः प्रतिपादयतु महोदय को अर्थः। नाम तदेव तच्छब्देन अभ्रः ग्राह्यः, अभ्रङ्ग्राह्यम्, अभ्रम् आत्मा यस्य। आत्मन् शब्दस्य बहवः अर्थाः भवन्ति। स्वं, स्वयम् इत्यर्थः भवति, अथवा लक्षणया स्वकीयम् इत्यपि अर्थः भवितुमर्हति। नाम अभ्रं स्वकीयम् अस्ति यस्य, अथवा सम्बन्धः, अभ्रेण सम्बन्धः अस्ति यस्य, सः अभ्रमातङ्गः। यद्यपि तदेव आत्मन् शब्दस्य स्वयम् इति अर्थः भवति खलु, साक्षात् अर्थः तु सः अत्र आगच्छति। स्वम् इति, स्वं नाम स्वकीयम् इत्यर्थः। नाम अभ्रं यस्य अस्ति, तर्हि अत्र ऐतिह्यार्थः योजनीयः भवति। नाम अभ्राणाम् अधिष्ठाता अस्ति एषः, अतएव कल्पद्रुमे उक्तम्। अतः अत्र आत्मन् शब्देन तस्य अधिष्ठातृत्वम् अवगन्तव्यम्। केचन अर्थाः साक्षात् नापि लभ्यन्ते, प्रसङ्गानुरोधेन ते अर्थाः तत्र अड्जस्ट् करणीयाः भवन्ति। हम्म? अथवा अभ्रम् आत्मा यस्य सः अभ्रात्मकः, तर्हि आत्मा नाम आत्मना तत्र किं ग्राह्यम्? आत्मा, आत्मन् शब्दस्य अन्ये अर्थः स्वीकर्तुं शक्यते। स्वार्थे अपि आत्म इति भवति खलु, पश्यतु अत्र। आत्मन् आत्मा यत्नो धितिर्बुद्धिः स्वभावो ब्रह्मवर्ष्म च। अत्र अन्येपि अर्थाः सन्ति, बहवः अर्थाः सन्ति। हम्म। स्वकीयं रूपं, यत्नः, मनः, बुद्धिः, जीवः ब्रह्मणि, स्वयमेव। स्वयम् इत्यपि अर्थः भवति, स्वम् इत्यपि अर्थः भवति। तत् स्मरामि, अत्र नास्ति, द्रष्टव्यम्। तर्हि स्वरूपार्थः यदि स्वीक्रियते तर्हि तु अभ्रं रूपं यस्य, तदपि भविष्यति। आत्मन् पर्यायेषु एतत् स्वभाव इत्यर्थे अथवा स्वरूपार्थे अपि अस्ति खलु आत्मन् शब्दः। तर्हि तदेव यद् मया उक्तम् अधुना, नाम अभ्रं रूपं यस्य इत्यपि भवितुमर्हति। एवं सङ्गतिः करणीया। सम्यक्। अस्तु इत्युक्ते महोदय यः मतङ् यस्य स्वरूप मेघवत् बादल ही अस्ति। रूप, बादल रूप है जिसका। बादल रूप अस्ति। सम्यक् महोदय। अग्रिमं नाम अस्ति ऐरावणः। इरया उदकेन वणति, नाम शब्दं करोति। तर्हि इरया नाम तत्र मेघेन सम्बन्धः अधुना उक्तः एव खलु, अतः जलेन साकमपि सम्बन्धः आगच्छति। पुनः इरया, इरा इति उपपदे वणधातोः नन्दीग्रीवचादिविनुडिन चैतन्येन अच् प्रत्ययः। इरा वण अ, इरावण इति जातः खलु। ततः इरावणः एव ऐरावणः इति स्वार्थे प्रज्ञादिभ्यश्च इत्यनेन अण् प्रत्ययः भवति। ऐरावणः इति रूपं सिद्धं भवति। इरा सुरा, वनम् उदकं यस्मिन्, एवमपि विग्रहः क्रियते। उभयथापि विग्रहे पूर्वपदासंज्ञायामकः इत्यनेन णत्वं भवति। इरावणः, ऐरावणः इति रूपं सिद्धं भवति। इरावणे भवः, ऐरावणः, एवं रीत्या व्युत्पत्तिभेदाः सन्ति। अन्तिमं नाम अस्ति महोदय एक निमिषं महोदय, अत्र इरा सुरा वनम् उदकम् यस्मिन्, अस्य कः महोदय? इरा सुरा वनम् उदकम्।
सुराशब्दस्य अर्थः तत्र सुराशब्दस्य बहवः अर्थाः भवन्ति खलु। मद्यम् औषधम् अपि भवति। पश्यतु पर्यायशब्दान् पश्यतु। सुराहलिप्रिया हाला, हाला अपि भवति। पश्यतु विषम्। परिसृत वरुणात्मजा गन्धोत्तमा प्रसन्ना इरा कादम्बरी परिसृत मदिरा कश्य मद्य वारुणी मधु हाला। बहवः अर्थाः सन्ति। प्रसिद्धार्थः तु अयमेव कः मदिरा। परन्तु हाला अपि दृश्यते है, तथापि अस्ति। इत्युक्ते महोदय अत्र यः सुरा मद्यम्। इति शब्दप्रयुक्तः तस् इरा इति शब्दस्य पर्यायरूपेण हाँ हाँ, इरा इज प्रयुक्तः इक्वल टू सुरा। सुरा। मद्यम् इति अर्थे अपि अस्ति इरा इति। मद्यम्। भूमि इति अर्थे अपि अस्ति न महोदय इरा इति। हाँ भवितुम् अर्हति। इरा इत्युक्ते महोदय सुरा वनम् उदकं यस्मिन् इत्युक्ते महोदय। इरा वनम्। वनशब्दः उदकार्थे जलार्थे अपि प्रयुक्तः वर्तते। तर्हि इरा या अस्ति सा उदकं नाम जलम् अस्ति। इरा इरा शब्दस्य अपि यद्यपि जलमेव अर्थः, परन्तु अत्र विशेषेण इरा शब्दः सुरार्थे प्रयुज्यते। सुरापानम् अपि कुर्वन्ति खलु क्वचित्, तथापि दृश्यते तेषाम्। यद्यपि तत्र अर्थान्तरमेव स्वीकरणीयमिति मम मतिः। नहीं तो फिर वो जैसे कुरान का खुदा कहता है कि सातवें आसमान पे जन्नत पे तुम्हें शराब के तालाब मिलेंगे, 72 हूरें मिलेंगी, तो उस कॉन्सेप्ट से समानता हो जाती है। काश्चन कथाः मनोरञ्जनार्थम् अपि भवति। अर्थभेदः कल्पनीयः, अर्थभेदः बहवः भवन्ति, तदर्थं द्रष्टव्यं सः धर्मशास्त्रस्य इत्युक्ते विषयः। इत्युक्ते महोदय सुरा उदकं यस्मिन्। हाँ हाँ, तथा अस्तु। सः इरावणः भवति। तर्हि इरावणः वस्तुतः कः? यत इरावणे भवः ऐरावणः इति उच्यते खलु। इरावणः कः तद् द्रष्टव्यम्। उदकम् इत्युक्ते जलमेव किल महोदय आम्, तत्र। जलमेव जलमेव। अस्तु। सुरा उदकं यस्मिन्। हाँ, अद्यत्वे। प्रायः तदेव तदेव समुद्रार्थे इरावणशब्दः प्रयुक्तः अत्र। आम्। हम्म। तस्मिन् भवः, यतः तत्र जातः खलु एषः, अतः ऐरावतः अस्ति इति। सम्यक् पश्यन्तु, अस्तु। पौराणिकप्रसङ्गमपि पश्यन्तु, तदनुसारं सङ्गतिं कुर्वन्तु। अन्यथा एषा व्युत्पत्तिग्राह्या इति नास्ति खलु। पूर्वम् इरया उदकेन वणति इत्युक्तं खलु। तदपि तद् स्वीकुर्वन्तु, यद् रोचते तत् स्वीकुर्वन्तु। अद्यत्वे सर्वे ऐरावणः एव भवन्ति। हाँ, रावणः यथा ऐरावणः आसीत्। आम् इरायाः पानं कुर्वन्ति ऐरावणः। रावणः हा, अस्तु। न, ऐरावणः तु गजाः। समुद्रमन्थने प्राप्तः नागः वा? प्राप्तः कः? गजः। समुद्रमन्थनं कृत्वा गजः गजः। गजः। आम्। नागः इति गजः न वा? ओ, नागः इति पर्वतः खलु। सर्पः अपि। सर्पः। नगः नगः नागः नागः। पर्वतः नगः। नगः। नागः इति नगे, हस्ति नगे इति भवः नागः। हस्त्यर्थे अपि अस्ति वा? द्रष्टव्यं स्यात्। अस्ति अस्ति हा, प्रायः। भवति तर्हि अस्तु। पश्यामः अन्तिमं शब्दम्। अभ्रमुवल्लभः। अभ्रमुवल्लभः इति अस्ति तत्र पश्यतु। अभ्रे माति। हम्म? अभ्रे खे, अत्र अभ्रशब्दः आकाशार्थे स्वीकृतः। अभ्रे अर्थात् खे नाम आकाशे। माति माने न भ्राम्यति वा इति। अभ्र उपपदे मा धातोः बाहुलकाद् उप्रत्ययः, उणादिप्रत्ययः एषः। अभ्र मा उ, बाहुलकादेव
मा इत्यत्र आकारस्य लोपः। आतु लोपे इति चैत्यनेन भवति, तदपि द्रष्टव्यम्। आलोपः जातः तर्हि अभ्रमु अभ्रमु इति सिद्धम्। सम्यक्। अभ्रमु अभ्रमोः वल्लभः, अभ्रमु वल्लभः। अभ्रमु शब्दः यः अस्ति सः प्रयुज्यते, पश्यन्तु, अभ्रमु अभ्रमुः ऐरावतस्त्री। ओहो, एवं वा? अमरे अमरेपि आगच्छति खलु अभ्रमु शब्दः, अग्रे आगच्छेत्। अभ्रमु। हा, हा। ऐरावतस्य हस्तिनी, ओहो, तस्य अपि एका महिला अस्ति तस्य सविधे, तस्य वल्लभा महोदय। वल्लभा। हाँ, अभ्रमु वल्लभ। पत्नी। हाँ, पुष्पदन्ता सार्वभौम। अस्तु, भवतु। अस्ति, अग्रे आगच्छेत् कदाचित्। हाँ, तर्हि ऐरावतस्य पत्नी वा हाँ, अभ्रमु? पत्नी। अस्तु। स्त्री महिला कापि हा स्यात्। सा अभ्रमुः अस्ति, तस्याः अभ्रमोः। तथा चेत् तु अभ्रमोः इति न स्त्रीणि। भवेत् खलु। हाँ, भवति, अभ्रमोः इत्यपि भवति, विकल्पेन भवति खलु। हाँ। धेनोः धेन्वाः इतिवत्, अभ्रमोः अभ्रम्वाः इतिवत्। अभ्रमोः वल्लभः एषः अस्ति, कः? ऐरावतः। ऐरावतः, अतः अभ्रमुवल्लभः इत्यपि उच्यते, एवं खलु। ऐरावतः इत्यपि वक्तुं शक्यते। ऐरावणः, ऐरावतः। ओ, ऐरावतः तु पूर्वमेव अस्ति। हाँ। वल्लभशब्दस्तु वल्ल धातोः अभच् प्रत्यये कृते सिद्ध्यति। अग्रे आगच्छेत् चेत् तत्र पठनीयम्। प्रियः। अस्तु, भवतां केऽपि प्रश्नाः समूहे आसन्? महोदय महोदय, अत्र अभ्रमो यः ओकारः श्रूयते, महोदय अत्र किम् अस्ति महोदय? अलुक् समासः अस्ति? नास्ति, अधुनैव साधितः खलु अभ्रमु शब्दः, उप्रत्ययान्तः। अभ्रमु इति अस्तु उकारान्तः अस्तु शब्दः अस्ति। अस्तु अस्तु, अग्रे विग्रहः दत्तः महोदय। अभ्रमो बाहुलकाद् उः। अस्तु, अवगतं महोदय। अस्तु, कः प्रश्नः आसीत् समूहे? शक्राणि शिवानि तद्वत् अयमपि साधुः टङ्कणस्य दोषः वर्तते। शिवम् आनि अण विधानम् इति सः। ततः अण्त्वात् ङि विधानम् इति साधुः किल। कुत्र दोषः? अनप्राणनेति धातोः णिचि किपि जातमस्ति, तत्तु दोषः। क्विपि इति करणीयं, क्विपि णिजन्तलोपे णिन्तत्वाश्रित्य ऋण्यभ्यङ्गसूत्रेण शिवानि। हा, कः संशयः, वदतु। महोदय, मम संशयः अस्ति महोदय, अत्र उपपाद्यसमासं कृत्वा हा, शिवानी इति पदं सिद्ध्यति। हा, तत्र महोदय अण् प्रत्ययं योजयित्वा शिवान् इति लभ्यते महोदय। तत् अणत्वात् टिड्ढाण् अणि इति सूत्रेण नीट् प्रत्ययस्य विधानं कृत्वा शिवानी लभ्यते। समानरीत्या महोदय शक्राणि इति अपि व्युत्पत्ति महोदय अत्र पुस्तके क्विप् योजित्वा दत्ता महोदय। एवं सम्भवति वा महोदय? शिवम् आनयति, ब्रह्माणं वा आनयति। शिव उपपदे कर्मण्युपपदे अनधातोः णिच्। शिव अन् इ, णिचः इ अवशिष्यते, उपधः वृद्धिः। शिव आन इ, सम्यक्। तथा कर्तृर्थे क्विप् भवति। आनयति अर्थात जीवयति, उसको जीवन कराती है, देती है, कुछ भी इस अर्थ में क्विप भविष्यति। क्विपः सर्वलोपः, सम्यक्। तदनन्तरं णिच् लोपः भवति, केन? अणेरणिति, एवं खलु। णिच् लोपे का स्थितिः जाता? शिव आन् इति स्थितिः जाता। इदानीं क्विपः तु सर्वलोपः भवति, कर्तृर्थे सः अस्ति। अतः एषः इदानीं नान्तः शब्दः अस्ति, शिवान्।
सम्यक्। अस्मात् स्त्रीत्वविवक्षायां नान्तलक्षणः ङीप्रीन्यभ्यो ङीपित्यनेन भविष्यति। शिवानि ब्रह्माणि सिद्धं खलु। टिड्ढण इति न सम्भवति, तत्तु तदर्थं टित् ढ अण् अञ् इत्यादयः भवेयुः, तादृशाः अत्र न उक्ताः खलु। ज्ञायते? न, महोदय, प्रथमं सोपानम् अस्ति शिवं योग अण्। अण् केन आनीतः भवता? न, अण् इति प्राणे धातु महोदय। नहीं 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 भैया, देखिए अन्न प्राणने न भवता यत्र सन्देशे अण इति लिखितः सः कः, धातु वा प्रत्ययो वा? न महोदय, प्रत्ययो वा। कर्मणि अण् इति सूत्रेण शिव इति उपपदम् अस्ति चेत् अण् धातुः णिजन्तात् अण्, अच्छा अच्छा, निजन्तात् णिजन्तात्। हाँ, अण् इति प्रत्ययं योजयित्वा हाँ, तत्र महोदय अण् इति प्रत्ययेन एव नेर् इति सूत्रेण इकारस्य लोपः भवितुमर्हति महोदय। तत्र क्विप् प्रत्ययस्य हाँ, योजनं हाँ, अस्ति वा अनिडादौ महोदय? अनिडादिः आर्धधातुकः एव अण्, यदि कर्मण्यण् इति आश्रितः भवता तर्हि णेर्लोपे सति शिव आन तत्र महोदय शिवान इति अकारान्तशब्दस्य सेत्स्यति। तथा अण्णन्तलक्षणं ङीपि, अकारान्त लभते महोदय, तत्र ढण् इति सूत्रे। हाँ, ङीपि शिवानि इति साधितुं शक्यते। सः अपि एकः प्रकारः, यत्र शुद्धिकौमुदीग्रन्थो वा एषः, अथवा न न महोदय, एषा तु जानीमहे इति। शब्दान् जानीमहे, मम गुरुणा आम् रचितः। आम् महोदय, आम् आम् महोदय। कुय्वन्ततया अपि साधयितुं शक्यते, उभयतः शक्यते। अस्तु, हाँ, इत्युक्ते महोदय महोदय क्विप् इति प्रत्यये यत्र उपपदं कर्म अस्ति, हम्म। कर्मकारकम् अस्ति, तत्रापि महोदय प्रयोक्तुं शक्यते। शक्यते, कः क्लेशः, कोऽपि निर्बन्धः नास्ति। क्विप् अस्तु क्विप् अस्तु। विधानम् उपपदे सति न यतोहि भवेत् इति निर्बन्धः नास्ति, न, पठिष्यते अग्रे। उपपदं तु अस्ति महोदय, कर्मकारकम् अस्ति महोदय, उपपदं तु सत्यं महोदय, भवतु नाम, सुप्ति। भवतु नाम। अस्तु अस्तु अस्तु। यतोहि घञ् महोदय क्विप् च इति सूत्रं तत्र लिखितं महोदय व्याख्याने। तत्र करं कारकम् इति न प्रयुज्यते। कुत्र? क्विप् च इति यदि महोदय सूत्रम् उद्घाटयतु तत्र लिखितं महोदय। एकक्षणं शिवम् अतः आनय। मम मनसि कश्चन भ्रमः उद्भवति। तथा चेत् द्रष्टव्यं, तथा चेत् हाँ द्रष्टव्यं, हाँ, पश्यामि। धन्यवादः महोदय, धन्यवादः। तथा चेत् द्रष्टव्यम्। एकक्षणं, सूत्रपाठः क्विप् च इत्यत्र कथयति खलु। आम् आम् महोदय, का आम्। व्याख्या? तत्र महोदय व्याख्यां कुत्रचित् वदतु। लिखितं, बालमनोरमाया लिखितं, कुत्रचित् लिखितं महोदय। अहं प्रेषयामि महोदय, कुत्र लिखितः। अस्तु, चिन्ता नास्ति, एकवारं प्रेषयतु। हाँ, प्रेषयिष्यामि महोदय। यत् कर्मण्युपपदे सति क्विप् न सम्भवति, अथवा क्विपः अ, अ, क्विपं प्रबाध्य अण् भवति, किं भवति इति एकवारं प्रेषयतु। अधुना स्मरति चेत् पश्यामि, अन्यथा प्रेषयतु, पश्चात् विचारयामः। कुत्रचित् न्यास् इति लिखितं महोदय, अहं सम्यक् न स्मरामि। अस्तु, पश्चात् दृष्ट्वा वदतु एकवारम्। अहं न स्मरामि तथा, स्मारयति किञ्चित्, चेत् ततः हाँ विचारयिष्यामि। आम् आं प्रेषयिष्यामि महोदय, निश्चयेन धन्यवादः। आं निश्चयेन उत्तमं। तथा अस्ति चेत् अवश्यं विचारयिष्ये। हाँ, हा, तर्हि मङ्गलाचरणं कुर्मः। अन्यः कोऽपि प्रश्नः भवताम् अद्यतनकक्षाम् आदाय? अस्तु, उत्तमः विषयः। भवता सः विषयः यदि कुत्रापि लक्षितः व्याख्याने, तर्हि अवश्यं सः विषयः विचारणीयः। वयं विचारिष्यामः, तो भवान् अन्विष्य वदतु। अस्तु, तर्हि मङ्गलाचरणं भवतु। ॐ विश्वानि देव सवितर्तुतानि परासुव, यद्भद्रं तन्न आसुव।
यस्य ज्ञानदया सिन्धोरगाधस्यानघा गुणाः सेव्यतामक्षयो धीराः सश्रिये चामृताय च। एवञ्च अमरकोशः इत्याख्यस्य ग्रन्थस्य प्रथमकाण्डस्य स्वर्गवर्गस्य 45 पाठः अस्माकं क्रमे सम्पन्नतां गतः। अग्रिमे पाठे अग्रिमं पद्यमादाय उपस्थिताः भविष्यामः। तावता नमः सर्वेभ्यः, भवद्भ्यः, श्रोतृभ्यः।